श्रीगणेशाय नमः। साम्ब उवाच आदिदेव नमस्तुभ्यं प्रसीद मम भास्कर। दिवाकर नमस्तुभ्यं प्रभाकर नमोऽस्तु ते। सप्ताश्वरथमारूढं प्रचण्डौ कश्यपात्मजं श्वेतपद्मधरं देवं तं सूर्यं प्रणमाम्यहं। लोहितं रथमारूढं सर्वलोकपितामहं महापापहरं देवं तं सूर्यं प्रणमाम्यहं। त्रैगुणं च महाशूरं ब्रह्मा विष्णु महेश्वरं महापापहरं देवं तं सूर्यं प्रणमाम्यहं। बृहिन्तं तेजःपुञ्जं च वायुमाकाशमेव च प्रभुं च सर्वलोकानां तं सूर्यं प्रणमाम्यहं। बन्धुकपुष्पसङ्काशं हारकुण्डलभूषितम् एकचक्रधरं देवं तं सूर्यं प्रणमाम्यहं। तं सूर्यं जगत्कर्तारं महातेजः प्रदीपनं महापापहरं देवं तं सूर्यं प्रणमाम्यहं। तं सूर्यं जगतां नाथं ज्ञानविज्ञानमोक्षदं महापापहरं देवं तं सूर्यं प्रणमाम्यहं। सूर्याष्टकं पठे नित्यं ग्रहपीडाप्रणाशनम् अपुत्रो लभते पुत्रं दरिद्रो धनवान् भवे। अमीशं मधुपानं च यः करोति रविर्दिने सप्तजन्म भवेद्रोगी प्रतिजन्म दरिद्रता। श्रीतैलमधुमांसानि यस्त्यज्येतु रविर्दिने न व्याधि शोकदारिद्र्यं सूर्यलोकं स गच्छते। श्रीगणेशाय नमः। देवराजसेव्यमान पावनाङ्घ्रिपङ्कजं व्यालयज्ञसूत्रमिन्दुशेखरं कृपाकरं नारदादियोगिवृन्दवन्दितं दिगम्बरं काशिकापुराधिनाथ कालभैरवं भजे। भानुकोटिभास्वरं भवाब्धितारकं परं नीलकण्ठमीप्सितार्थदायकं त्रिलोचनं कालकालमम्बुजाक्षमक्षशूलमक्षरं काशिकापुराधिनाथ कालभैरवं भजे। शूलटङ्कपाशदण्डपाणिमादिकारणं श्यामकायमादिदेवमक्षरं निरामयं भीमविक्रमं प्रभुं विचित्रताण्डवप्रियं काशिकापुराधिनाथ कालभैरवं भजे। भुक्तिमुक्तिदायकं प्रशस्तचारुविग्रहं भक्तवत्सलं स्थितं समस्तलोकविग्रहं विनिङ्क्वणन्मनोज्ञ हेमकिङ्किणीलसत्कटिं काशिकापुराधिनाथ कालभैरवं भजे। धर्मसेतुपालकं त्वधर्ममार्गनाशकं कर्मपाशमोचकं सुशर्मदायकं विभुं स्वर्णवर्णशेषपाशशोभिताङ्गमङ्गलं काशिकापुराधिनाथ कालभैरवं भजे। रत्नपादुका प्रभाभिरामपादयुग्मकं नित्यमद्वितीयमिष्टदैवतं निरञ्जनं मृत्युदर्पनाशनं करालद्रष्टमोक्षदं काशिकापुराधिनाथ कालभैरवं भजे। अट्टहासभिन्नपद्मजाण्डकोशसन्ततिं दृष्टिपातनष्टपापजालमुग्रशासनम् अष्टसिद्धदायकं कपालमालिकाधरं काशिकापुराधिनाथ कालभैरवं भजे। भूतसङ्घनायकं विशालकीर्तिदायकं काशीवासलोकपुण्यपापशोधकं विभुं नीतिमार्गकोविदं पुरातनं जगत्पतिं काशिकापुराधिनाथ कालभैरवं भजे। कालभैरवाष्टकं पठन्ति ये मनोहरं ज्ञानमुक्तिसाधनं विचित्रपुण्यवर्धनं शोकमोहदैन्यलोभकोपतापनाशनं प्रयान्ति कालभैरवाङ्घ्रिसन्निधिं नराध्रुवम्। श्रीगणेशाय नमः। घृणिर्मे शीर्षकं पातु सूर्यः पातु ललाटकम् आदित्यः पातु नेत्रे द्वे श्रोत्रे पातु दिवाकरः नासिकां च त्रयी पातु पातु गण्डस्थले रविः पातुत्तरोष्ठमुष्णान शूरधरोष्ठमहर्पतिः दन्तान् पातु जगच्चक्षुः जिह्वां पातु विभावसुः वक्त्रं पातु सहस्रांशुः चुबुकं पातु शङ्करः पार्श्वे पातु पतङ्गच्च
पृष्ठं पातु प्रभाकरः कुक्षिं दीनमणिः पातु मध्यं पातु प्रजेश्वरः पात्वंशु मालिनाभिं मे कटिं पात्वमराग्रणे पुरु पातु ग्रहपतिः जानोनि पातु सर्वगः जङ्घे धामनिधिः पातु गुल्फो पातु प्रभाकरः मार्तण्ड पातु पादो मे पातु मित्रोऽखिलं वपुः इदमादित्यनामाख्यं कवचं धारयत् सुधिः सदीर्घायुः सदा भोगे स्थिरसम्पद्विजायते धर्मसञ्चारिणे लोके तये श्रीसूर्यवर्मणा आवृत्तं पुरुषं द्रष्टो मशक्ता भयविह्वला मित्रो यन्तोद्भवन्तस्तं तिरस्कर्तुं तदक्षमं विरोधिनस्तु सर्वत्र तदाचरणतत्परः दारिद्र्यं चैव दौर्भाग्यं मारकस्तिव दह्यते सूर्येति सुरराजेति मित्रेति सुमना स्मरण पुमन्न प्राप्नुयात् दुःखं शाश्वतं सुखमश्नुते सर्वोन्नत गुणाधारं सूर्येणाशु प्रकल्पितं कवचं धारयेद्यस्तु तस्य स्यादखिलं वशं सदा गदाधरस्यापि छेत्तुं किञ्च तदक्षयं तस्य हस्ते च सर्वापि सिद्धिः प्रत्ययदायिनिः सुखस्वपि यदा सूरः स्वस्य वर्मोपविष्टवान् याज्ञवल्क्योस्तवान् सप्त समक्षं हृदये मुदा सघृणि सूर्य आदित्यस्तपन सवितारविः कर्म साक्षी दिनर्मणि मित्रोर्भानुर्विभुर्हरिः द्वादशैतानि नामानि त्रिसन्ध्यव्यः पठेन्नरः तस्य मृत्युभयं नास्ति सपुत्रो विजये भवेत् द्वाभ्यां त्रिभिस्त्रिभिर्व सन्मन्त्रपद्धतिं विज्ञायाष्टाक्षरीमेताम् ओङ्कारादि जपेत् कृते मन्त्रात्मकमिदं वर्म मन्त्रवदोपयेत् तथा अमन्दविदुषः पुंसो दातुं तदुर्लभं खलु दुर्लभं भक्तिहीनानां सुलभं पुण्यजीविनां य इदं पठते भक्त्या शृणुयाद्वा समाहितः तस्य पुण्यफलं वक्तुमशक्यं वर्षकोटिभिः इति श्रीसूर्यकवचम्। ॐ ह्रां ह्रीं ह्रूं सः सूर्याय नमः। ॐ श्रां श्रीं श्रौं सः चन्द्राय नमः। ॐ क्रां क्रीं क्रौं सः भौमाय नमः। ॐ ब्रां ब्रीं ब्रौं सः बुधाय नमः। ॐ ग्रां ग्रीं ग्रौं सः गुरुवे नमः। ॐ द्रां द्रीं द्रौं सः शुक्राय नमः। ॐ प्रां प्रीं प्रौं सः शनैश्चराय नमः। ॐ भ्रां भ्रीं भ्रौं सः राहवे नमः। ॐ स्रां श्रीं श्रौं सः केतवे नमः। श्रीगणेशाय नमः। जपाकुसुम संकाशं काश्यपेयन्महाद्युतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं दधिशङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भुर्मुकुटभूषणं धरणिगर्भसम्भूतं विद्युत्कान्ति समप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहं प्रियङ्गुकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं देवानां च ऋषीणां च गुरुं काञ्चनसन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्वरम् अर्धकायं महावीर्यं चन्द्रादित्यविमर्दनं सिंहिकागर्भसम्भूतं तं राहुं प्रणमाम्यहं
पलाशपुष्पसङ्काशं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम् इति श्रीव्यासद्मुखोद्गीतं यः पठेत् सुसमाहितः दिवा वा यदि वा रात्रौ विघ्नशान्तिर्भविष्यति नरनारी नृपाणां च भवेत् दुःस्वप्ननाशनम् ऐश्वर्यं तुलं तेषाम् आरोग्यं पुष्टिवर्धनं ग्रहनक्षत्रजः पीडा तस्कराग्निसमुद्भवा ता सर्वः प्रशमं यान्ति व्यासो ब्रूते न संशयः इति श्री आदित्यादि नवग्रह स्तोत्रम्।